श्रीकृष्ण परब्रह्मणे नमः। श्रीमद्भगवद्गीता अथ पंचदशोऽध्यायः पुरुषोत्तमयोगः। श्रीभगवानुवाच ऊर्ध्वमूलमधःशाखम् अश्वत्थं प्राहुरव्ययं छन्दांसि यस्य कर्माणि अष्टं वेद स वेदवित् अधश्चोर्ध्वं प्रस्तुता तस्य शाखा गुरुप्रवृत्तां विजयप्रवाला अध्यक्षमूला तु सन्ततानि कर्मानुमन्दिरे मनुष्यलोके तरूपमच्छेद तदूपं लभ्यते दान्तो न चाले यत् सम्प्रदिष्टा असन्तमेनं सुधिरो न मूलम् असन्तसस्तेन तुदेन चित्वा ततः पदं तत्पदिमानितव्यं यस्मिन् दता न विवर्तन्ति भूयः तनेन चाद्यं पुरुषं दपद्ये यद प्रवृत्तिः रस्तु का पुराणी निर्माणमोहा नित्यसङ्गदोषा अचात्मनिन्या निधि उत्तकामा मन्वैति मुक्ता सुखदुःखसङ्गे गच्छन्त्यमूढा ननमव्ययन्त न तत्पाशयके सूर्या नित्यसाङ्गो न पावता यद्यत्मानकी वर्तन्ते कत्कामवमव। ॐ शान्ति शान्ति शान्ति। वसुदेवसुतमेवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम् अगसीपुष्पसङ्काशम् आलरूपुरशोभितं रत्ननङ्गनकेयूरं कृष्णं वन्दे जगद्गुरुम् कुटिलायत संयुज्यं पूर्णचन्द्रविपाननम् इरशर्कुण्डल अरण्येवं कृष्णं वन्दे जगद्गुरुम् मन्दारगन्धसंयुज्य चारुहासं चतुर्भुजं बर्हिपिञ्चावचोराङ्गं कृष्णं वन्दे जगद्गुरुम् उत्फुल्लपद्मभद्राक्षं नीलजीमूर्धसन्निभं शिरोरत्नं कृष्णं वन्दे जगद्गुरुम् रुक्मिणीकेलिसंयुज्यं पीताम्बरशोभितम् आभृतदर्शिदन्नं कृष्णं वन्दे जगद्गुरुम् गोपिकानां तु चर्वण्वा कुङ्कुमाङ्गितरक्षसं सीविकेवं महेश्वासं कृष्णं वन्दे जगद्गुरुम् शिवं शान्तं महोरस्तं मनमालारिजार्चितं शङ्खचक्रहरं देवं कृष्णं वन्दे जगद्गुरुम् ॐ शान्ति शान्ति शान्ति।